किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवत सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरोरक्षेण मुखं वै धरणीसुतः श्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा
वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणम् भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम् भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः इति श्रीमार्कण्डेयपुराणे मङ्गलकवचं सम्पूर्णम्। शतं साग्रम् अपमृत्यु विवर्जिता। देहान्तरं
कवचम् सम्पूर्णम्। तुलसी श्री महादेवी नमः पंकजधारिणी शिरो में तुलसी पातु भालं पातु यशस्विनी दृशौ मे पद्मनयना श्री सखी श्रवणे मम घ्राणं पातु सुगन्धा मे मुखं च सुमुखी मम। जिह्वां मे पातु शुभदा कण्ठं विद्यामयी मम स्कन्धौ कल्लारिणी पातु हृदयं विष्णुवल्लभा। पुण्यदा मे पातु मध्यं नाभिं सौभाग्यदायिनी कटिं कुण्डलिनीं पातु गुल्फौ नारदवन्दिता। जननी जानुनी पातु जङ्घे सकलवन्दिता नारायणप्रिया पादौ सर्वाङ्गं सर्वरक्षिणी। सङ्कटे विषमे दुर्गे भये वादे महाहवे नित्यं हि सन्ध्ययो पातु तुलसी सर्वतः सदा। इतीदं परमं गुह्यं तुलस्याः कवचामृतं मर्त्यानां मृतार्थाय भीतानामभयाय च मोक्षाय च मुमुक्षूणां ध्यानिनां ध्यानयोगकृत् वशाय वश्यकामानां विद्यायै वेदवादिनां। द्रवीणाय दरिद्राणां पापिनां पापशान्तये द्रवीणाय दरिद्राणां पापिनां पापशान्तये। अन्नाय क्षुधितानां च स्वर्गाय स्वर्गमिच्छतां पशव्यं पशुकामानां पुत्रदं पुत्रकाङ्क्षिणाम्। राज्याय भ्रष्टराजानाम् अशान्तां न च शान्तये भक्त्यर्थं विष्णुभक्तानां विष्णौ सर्वान्तरात्मनि। जाप्यं त्रिवर्गसिद्ध्यर्थं गृहस्थेन विशेषतः उद्यन्तं चण्डकिरणम् उपस्थाय कृताञ्जलि।
सन्निधिम् मम प्रियकरं नित्यं हरिभक्ति विवर्धनं यास्यामृतप्रजा नारी तस्या अङ्गं प्रमार्जयेत् सा पुत्रं लभते दीर्घ जीविनं चाप्यरोगिणं बन्ध्याय मार्जयेदङ्गं कुशैर्मन्त्रेण साधकः सापि संवत्सरा देव गर्भं धत्ते मनोहरम् अश्वत्थे राजवश्यार्थी जपेदग्रे सुरूपभाक् पलाशमूले विद्यार्थी तेजोर्थ्यभिमुखो रवे कन्यार्थी चण्डिकागे शत्रुहत्ये गृहे मम श्रीकामो विष्णुगेहे च उद्याने स्त्रीवशा भवेत् किमत्र बहुनोक्तेन शृणु सैन्येश तत्त्वतः यं यं काममधिध्याये तं तं प्राप्नोत्यसंशयं मम गेहगतस्त्वं तु नरकस्य वधेच्छया जपन् स्तोत्रं च कवचं तुलसीगतमानसः मण्डलातारकं हन्ता भविष्यसि न संशयः हरिर्विद्यां मम सर्वरक्षां न्यस्त्याङ्घ्रिपद्मः पतगेन्दुपृष्ठे दरारिचर्मास्सिगदेषु चाप पाशां दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्दसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदृष्टयोन्नीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मात् खिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्त्वस्तयोगा दथयोगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा
द्वयशीर्षामां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा यज्ञश्च लोका दवताञ्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्दवासङ्गवमात्तवेणुः नारायणः प्राणोदात्तशक्तिः मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे हृषीकेश उत्तार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथावात् सखो हुताशः गदे शनिस्पर्शनविस्फुलिङ्गे निष्पिण्ड्य जितप्रयासी कूष्माण्डवैनायक रक्ष रक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टि दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्दि छिन्दि चक्षुंषि चर्मच्छतचन्द्रछादय द्विषां घोनां हरपापुचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो होम्य एव वा सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षध्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान्
पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधुलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षुर्ध्व मदः समन्तात् दन्तर्बहिर्भगवान् नारसिंहः। प्रहापयं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः। चपलो दैत्यान् बाल्ये विनाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनि सत्तमा। दैत्यानानाविधा दुष्ट साधुरेव दृहखलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु ममोदरः। नयने भालचन्द्रस्तु गजास्य स्फोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। जानुजङ्घे ऊरू मङ्गलमूर्तिमान्। एकदं
बुद्धिः पादौ कुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नरत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारासुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गजाश्वान् विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः न भयं जायते तस्य यक्षरक्षः पिशाचतः जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् द्रुतम् मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतत् दिनानामेकविंशतिं तत्फलम् अवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् दर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीगणेशपुराणे गणेशकवचं सम्पूर्णम्। आरोग्यदायकं सूर्यकवचं
दशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ अस्य श्रीगायत्रीकवचस्य ब्रह्मा ऋषि गायत्री छन्दो गायत्री देवता। ॐ भूः ह्रीं बीजं भुवः णिं शक्ति स्वः यं कीलकं गायत्री प्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चवक्त्रां दशभुजां सूर्यकोटि समप्रभां सावित्रीं ब्रह्मवरदां चन्द्रकोटि सुशीतलाम् त्रिनेत्रां सितवक्त्रां च मुक्ताहार विराजितां वराभयाङ्कुशकुशा हेमपात्राक्षमालिकाः शङ्खचक्राब्ज युगलं कराभ्यां दधतीं परां सितपङ्कजसंस्थां च हंसारूढां सुखस्मितां ध्यात्वैवं मानसाम्भोजे गायत्री कवचं जपेत्। ब्रह्मोवाच विश्वामित्र महाप्राज्ञ गायत्री कवचं शृणु यस्य विज्ञानमात्रेण त्रैलोक्यं वशयेत् क्षणात्। सावित्री मे शिरः पातु शिखायाममृतेश्वरी ललाटं ब्रह्मदैवत्या भ्रुवौ मे पातु वैष्णवी कर्णौ मे पातु रुद्राणी सूर्या सावित्रिकाम्बके गायत्री वदनं पातु शारदा दशनच्छदौ द्विजान्यज्ञप्रिया पातु रसनायां सरस्वती साङ्ख्यायनेनासिकां मे कपोलो चन्द्रहासिनी
चिबुकं वेदगर्भा च कण्ठं पात्वघनाशिनी स्तनो मे पातु इन्द्राणी हृदयं ब्रह्मवादिनी उदरं विश्वभोक्त्री च नाभौ पातु सुरप्रिया जघनं नारसीही च पृष्ठं ब्रह्माण्डधारिणी पार्श्वो मे पातु पद्माक्षी गुह्यं गोगोप्त्रिकावतु ऊर्वोरोङ्काररूपा च जान्वोः सन्ध्यात्मिकावतु जङ्घयोः पातु अक्षोभ्या गुल्फयोर्ब्रह्मशीर्षका सूर्यापदद्वयं पातु चन्द्रापादाङ्गुलीषु च सर्वाङ्गं वेदजननी पातु मे सर्वदा नघा इत्येतत् कवचं ब्रह्मन् गायत्र्याः सर्वपावनं पुण्यं पवित्रं पापघ्नं सर्वरोगनिवारणम् त्रिसन्ध्यं यः पठेत् विद्वान् सर्वान् कामानवाप्नुयात् सर्वशास्त्रार्थ तत्त्वज्ञः स भवेत् वेदवित्तमः सर्वयज्ञफलं प्राप्य ब्रह्मान्ते समवाप्नुयात् प्राप्नोति जपमात्रेण पुरुषार्थाश्चतुर्विधान् इति विश्वामित्रसंहितोक्तं गायत्रीकवचं सम्पूर्णम्।